नमस्कार मित्राणि, शुभसन्ध्या। मेघदूतस्य चर्चासत्रे अद्य तृतीयश्लोकं वयम् आलोचनां कुर्मः। पूर्वमेघस्य तृतीयश्लोकः अस्ति। पूर्वं वयं मेघदूतस्य परिचयः पुनश्च प्रथमद्वितीयश्लोकं च चर्चां कृतवन्तः। तत् सत्रं ये न दृष्टवन्तः तत् ऐ बटन् मध्ये उपलभ्यते, तद् गत्वा द्रष्टुं शक्नुवन्ति। अद्य चर्चां कुर्मः पूर्वमेघस्य तृतीयश्लोकं। ये नूतनाः सन्ति ते इन्स्टाग्राम् द्वारा फॉलो कर्तुम् अर्हन्ति। तत्र भवन्तः नियुक्तिसम्पर्कीयसूचनाः प्राप्स्यन्ति। टेलिग्राम् मध्ये अपि प्रविशन्तु। टेलिग्राम् तः अपि भवन्तः PDF आदिकं प्राप्स्यन्ति। मेघदूतं भवति एकं महत्त्वपूर्णं विषयः, यस्मात् सन्दर्भात् प्रत्येकपात्रतापरीक्षायाम् एव प्रश्नाः आगच्छन्ति एव। अतः लक्ष्यमस्ति सम्पूर्णं मेघदूतं वयं प्रतिदिनम् एकमेकं श्लोकं पठामः इति। आरम्भं कुर्मः। ततः पूर्वं मेघदूतं यदि पश्यामः चेत् वयं तद् मेघदूतं मन्दाक्रान्तछन्दस्य विरचितं भवति। मन्दाक्रान्तछन्दस्य नियमः किं भवति? 17 वर्णाः अत्र भवन्ति, 17 वर्णाः भवन्ति। क्षणमेकं, अत्र वर्णानां संख्या अस्ति एव 17 एव। तत्रापि पुनः किं भवति? 17 वर्णेषु प्रथमचतुर्थवर्णे एव विरामः नेतव्यः, पुनश्च षष्ठवर्णे विरामः, तदनन्तरमेव अन्तिमवर्णे विरामः। तद्वदेव मन्दाक्रान्तछन्दस्य अपि तत्र लक्षणं भवति, गुणं भवति। प्रथमचत्वारवर्णः उच्चैः भवति, अनन्तरं षष्ठवर्णः इत्युक्ते एते वर्णाः लघु भवन्ति उच्चारणे तेषां, पुनश्च अन्तिमसप्तवर्णः एव दीर्घः भवति अथवा गुरु भवति। एवं प्रकारेण अस्माकम् एतत् सम्पूर्णमेव गानीयमेव। आरम्भं कुर्मः। तस्य स्थित्वा कथमपि पुरा कौतुकाधानहेतु अन्तर्बाष्पश्चिरमनुचरो राजराजस्य दध्यो मेघालोके भवति सुखिनो आप्यन्यथा वृतिचेत कण्ठाश्लेष प्रणयिनि जने किं पुनर्दूरसंस्थे। पश्यन्तु, एतत् किञ्चित् पदच्छेदं कृत्वा अहम् अत्र स्थापितवान्। अत्रापि किञ्चित् पश्यन्तु। तस्य स्थित्वा कथमपि पुरा कौतुकाधानहेतो अन्तर्बाष्पश्चिरमनुचरो राजराजस्य दध्यो मेघालोके भवति सुखिना अपि अन्यथा वृतिचेत कण्ठाश्लेष प्रणयिनि जने किं पुनर्दूरसंस्थे। एतत् पदानां विच्छेदः भवति। ये खलु नूतनाः भवन्ति, किञ्चित् सन्धियुक्तशब्दान् पठितुं न शक्नुवन्ति, तेषां कृते एव अत्र सन्धिविच्छेदं कृत्वा एव पदच्छेदं कृत्वा एव अत्र उल्लिखितः अस्ति। पूर्वं वयं प्रथमद्वितीयश्लोके दृष्टवन्तः। प्रथमश्लोके मेघः तत्र रामगिरिपर्वते निवसति। द्वितीयश्लोके सः मेघं पश्यति। मेघं कुत्र पश्यति? न आश्लिष्टं सानु इत्युक्ते तत्र सः पश्यति रामगिरिपर्वतस्य उपरि भागे। अनन्तरं यदा सः मेघं पश्यति तदा किं भवति एतत् द्रष्टव्यमस्ति एव। अत्र सन्धियुक्तः अस्ति। अत्र बोधयामि चेत् कदाचित् पदानां विच्छेद इत्यादि विषये ज्ञानं न आगच्छति। अतः इतः भवन्तः पश्यन्तु किं वदति। तस्य स्थित्वा कथमपि पुरा कौतुकाधानहेतु अन्तर्बाष्पश्चिरमनुचरो राजराजस्य दध्यौ। दध्यौ इत्युक्ते अत्र अर्थं भवति चिन्तयति। सः चिन्तयति। कः चिन्तयति? कः चिन्तयति? न यक्षः चिन्तयति। अत्र पश्यन्तु, दध्यौ इति शब्दस्य अत्र अर्थं भवति चिन्तयति। एतत् ज्ञातव्यमेव सर्वेषां। दध्यौ इत्युक्ते चिन्तयति। कः चिन्तयति? न यक्षः चिन्तयति। अत्र तु यक्ष इति लिखितं नास्ति, यक्षस्य विशेषणपदानि सन्ति। अतः पश्यन्तु किं चिन्तयति? न चिरं दध्यौ। चिरं बहुसमयपर्यन्तम्, अधिकसमयपर्यन्तं चिन्तयति। कः चिन्तयति? न अनुचरः। अनुचरः इत्युक्ते कः? कस्य अनुचरः? न राजराजस्य। राजराजस्य
राजराजस्य अर्थात कुबेरस्य कुबेरस्य अनुचरः चीरं दध्यौ इत्युक्ते अत्र अर्थं भवति राजराजस्य कुबेरस्य अनुचरः कुबेरस्य अनुचरः कः अस्ति यक्षः यक्षः चीरं दध्यौ यक्षः चीरं दध्यौ यक्ष इति पदस्य अत्र प्रयोगः कालिदासः न कृत्वा राजराजस्य अनुचरः इति शब्दस्य प्रयोगं करोति राजराजस्य इत्युक्ते कुबेरः अनुचरः इत्युक्ते भृत्यः अथवा चाकरः मातृभाषा भवति एव भृत्यः इति भवति यक्षः चीरं दध्यौ यदा सः किं करोति तत्र रामगिरिपर्वतस्य आश्लिष्टं सानु मेघं पश्यति उपरि भागे यदा मेघः भवति तदा यदा सः मेघं तत्र पश्यति तस्मिन् समये सः चीरं बहु समयपर्यन्तं दध्यौ चिन्तयति किं वा करोमि यदा सः मेघं पश्यति सः चिन्तयति यथा वयमपि अनुक्षणमेव कमपि पश्यामः अनुक्षणमेव वयं बहु पुरातनमित्रं पश्यामः तदा किं वयं चकिता भवामः किञ्चित् चिन्तयामः किं वा वदामः तस्मै तथैव सः किं करोति चिन्तयति कः चिन्तयति न अनुचरः कस्य अनुचरः न राजराजस्य इत्युक्ते यक्षः अवगतवन्तः एतद् अन्तिमपङ्क्तिः अस्ति एव द्वितीयपङ्क्ते एव ये शब्दाः सन्ति चीरम् अनुचरो राजराजस्य दध्यौ यक्षः अस्ति यक्षस्य कृते अत्र शब्दः अस्ति अनुचरः इति कस्य अनुचरः राजराजस्य अनुचरः चीरं दध्यौ बहु समयपर्यन्तं यक्षः यदा रामगिरिपर्वतस्य उपरि भागे वप्रक्रीडायुक्तः एकं गजसदृशं मेघं पश्यति तस्मिन् समये सः चिन्तयति इतोपि तत्र केचन तस्य विशेषणपदानि सन्ति अन्तर्वास्प यदा सः मेघं पश्यति तस्मिन् समये तस्य मनसि बहु दुःखम् अस्ति यदा सः मेघं तत्र पश्यति तस्मिन् समये तस्य मनसि अत्यधिकं दुःखम् अस्ति एव तदेव अस्ति ततः पूर्वं किं वदति पश्यन्तु अग्रे किं वदति पश्यन्तु प्रथमपङ्क्ति तस्य स्थित्वा कथमपि तस्य इत्युक्ते अत्र मेघस्य पूरः इत्युक्ते अग्रे मेघस्य अग्रे कथम् अपि स्थित्वा यदा सः मेघस्य पुरतः गच्छति तदा सः किं करोति कथमपि तस्य पुरतः स्थित्वा कथमपि तस्य पुरः स्थित्वा किमपि कृत्वा तस्य पुरः इत्युक्ते तस्य अग्रे सः स्थातुम् इच्छति बहुदिनात् परम् एकं वयं मित्रं पश्यामः अस्माकं स्थितिः सम्यक् नास्ति तस्य स्थितिः बहु उत्तममस्ति स इदानीं प्रोफेसर् अभवत् इति चिन्तयतु भवान् एव तथैव विद्यार्थिवत् अस्ति अतः बहुदिनात् परं यदा भवान् स्वमित्रं पश्यति तस्मिन् समये भवान् किं चिन्तयति बहु कष्टम् अनुभवति तथापि भवान् चिन्तयति कथञ्चिदपि तस्य पुरतः भवामि इति तद्वदेव यद्यपि यक्षः अत्यन्तं दुःखितः अस्ति अतः द्वितीयपङ्क्तिमध्ये वदति अन्तर्वास्प तस्य मनसि बहु दुःखः अस्ति बहु खेदः अस्ति तथापि सः कथमपि किमपि कृत्वा तस्य मेघस्य पुरतः स्थित्वा इत्युक्ते तिष्ठति कौतुकाधानहेतु किमर्थं तिष्ठति किमर्थं स्थित्वा कालिदासं कश्चन पृच्छति किमर्थं यक्षः तस्य पुरः तिष्ठति तदा स वदति कौतुकाधानहेतु कौतूहलं कर्तुं किमपि कौतूहलं कृत्वा तस्य आकर्षणम् अत्र आनेतुं सः किं करोति चिन्तयति यतोहि मेघ तत्र रामगिरिपर्वतस्य उपरि भागे एव अस्ति यदि प्रयासं करोति चेत् सः यदि उच्चस्वरेण वदति चेत् अपि मेघः अत्र द्रष्टुं न शक्नोति अतः यक्षः किं करोति तस्य पुरः इत्युक्ते मेघस्य पुरतः स्थित्वा कथञ्चित् अपि स्थित्वा यद्यपि सः तत्र पुरः स्थातुम् अक्षमः आसीत् तथापि कथञ्चित् अपि तस्य पुरः स्थित्वा कौतुकाधानहेतु कौतूहलं कर्तुं किमपि कौतूहलं कार्यं कर्तुं चिन्तयति अवगतवन्तः एव प्रथम अथवा द्वितीयपङ्क्तिम् एकवारं तथा पुनः वदामि तस्य स्थित्वा कथमपि कौतुकाधानहेतु अन्तर्वास्प चिरमनुचरो
राजराजस्य दध्यौ राजराजस्य अनुचरः राजराजस्य अनुचरः भवति यक्षः अन्तर्बाष्पः मनसि दुःखं नीत्वा कौतुकाधानहेतुः किमपि कौतूहलकार्यं कर्तुं तस्य पुरः तस्य इत्युक्ते मेघस्य पुरतः कथम् अपि स्थित्वा किमपि कृत्वा तस्य पुरतः स्थित्वा चीरं दध्यौ बहुसमयपर्यन्तं चिन्तयति बहुसमयपर्यन्तं सः चिन्तयति मेघस्य पुरतः स्थित्वा बहुसमयपर्यन्तं चिन्तयति। तृतीयं पङ्क्तिं पश्यन्तु मेघालोके भवति सुखिना आप्यन्यथा वृति चेत् कण्ठाश्लेष प्रणयिनि जने किं पुनर्दूरसंस्थे किं वदति पश्यन्तु अत्र किं वदति सः अत्र कालिदासः अत्र वदति तृतीयपङ्क्तिमध्ये भवति किं वदति भवति क्रियापदमस्ति अत्र पश्यन्तु भवति कः भवति चेतः चेतः इत्युक्ते मनः मनः भवति केषां मनः न सुखीनां मनः भवति प्रश्न पुनः करोति एव भवति किं भवति न मनः भवति किं भवति न सुखी जनानां मनः केषां मनः न सुखीनः मनः सुखी जनानां मनः अपि सुखी जनानां मनः अपि अन्यथा वृत्ति अन्यं किमपि कर्तुम् अपि तेषां मनः गच्छति। पश्यन्तु किम् अत्र कालिदासः वदति भवति इत्युक्ते किमपि कर्तुम् इच्छा भवति केषां न सुखी जनानां ये सुखिनः सन्ति तेषां मनः अपि ये सुखी जनाः अस्ति सुखी जनाः सन्ति तेषां मनः अपि किमपि अन्यथा कर्तुम् इच्छा भवति। सुखी संसारे के सन्ति चाणक्यः अपि वदति न येषां समीपे सर्वम् अस्ति सर्वम् इत्युक्ते पुनः प्रश्नः भवति किं सर्वं न धनम् अस्ति परिवारः अस्ति तेषाम् अपि मनः परिवारः इत्युक्ते अत्र पत्नी नास्ति यक्षे अस्ति किन्तु यक्षे समीपे सम्प्रति पत्नी नास्ति अतः सः दुःखितः अस्ति किन्तु येषां समीपे पत्नी भवति कान्ता भवति ते सुखिनः सन्ति। यथा वयं पश्यामः सुखिनः के सन्ति इति मिमिस् आगच्छति एव येषां समीपे गर्ल्फ्रेण्ड् भवति ते सः सुखी अस्ति इति वदति। अतः इदानीं यक्षस्य समीपे तस्य कान्ता नास्ति तस्य प्रेमिका नास्ति अतः सः इदानीं दुःखी अस्ति किन्तु ये सुखी न सन्ति येषां समीपे पत्नी अस्ति सम्प्रति परिवारः अस्ति येषां निकटे ते किं सन्ति न सुखिनः सन्ति तेषां सुखिनानाम् अपि मनः चेतः इत्युक्ते मनः अपि अन्यथा वृत्ति अन्यं किमपि कर्तुमपि तेषां मनः गच्छति यद्यपि ते सुखिनः सन्ति तथापि तेषां मनः अन्यकार्यं कर्तुम् अपि इच्छा भवति। कदा इच्छा भवति तो अग्रे वदति मेघालोके मेघालोके मेघस्य आगमनसमये यदा मेघः आगच्छति तस्मिन् समये सुखी जनानां मनः अपि भिन्नकार्यं कर्तुम् इच्छा भवति। येषां समीपे पत्नी अस्ति येषां समीपे परिवारः अस्ति येषां समीपे धनम् अस्ति तेषां मनः अपि तेषां चेतः अपि अन्यकार्यं कर्तुम् इच्छा आगच्छति अन्यं कार्यं कर्तुं तेषां मनः अपि गच्छति। अवगतवन्तः इति चिन्तयामि। पुनरेकवारं पश्यन्तु मेघालोके भवति सुखिना अपि अन्यथा वृति चेत् अर्थात् यदा मेघः आगच्छति तत्र कालिदासः वदति यदा मेघः आगच्छति मेघस्य आगमनं यदा भवति तदा सुखिनः जनः अपि सुखी जनः अपि तस्य मनः अपि अन्यथा वृत्तिं कर्तुं प्रवर्तयति तस्य मनः अन्यं किमपि कार्यं कर्तुं तस्य इच्छा भवति। किं करोति न कण्ठाश्लेष कश्चन प्रश्नं करोति किं करोति सः कालिदासं पृच्छति एव तत्र यदि मेघः आगच्छति सुखी जनानां मनः अन्यं किमपि कर्तुम् इच्छा भवति तर्हि किं तद् कार्यं भवति कण्ठाश्लेष कण्ठाश्लेष इत्युक्ते कण्ठम् आश्लेषं कण्ठम् आलिङ्गनं कृत्वा धरो नाम स्वीकरोति किं करोति न कण्ठम् आलिङ्गनं कृत्वा सः स्वीकरोति। यदा मेघः आगच्छति तस्मिन् समये सुखी जनः अपि किं करोति अथवा सुखी जनस्य प्रणयिनी पत्नी किं करोति तस्य कण्ठम् आलिङ्गनं करोति। यदा सुखी जनः किं करोति तस्य समीपे सर्वम् अस्ति परिवारः अस्ति पत्नी अस्ति तस्मिन् समये यदा मेघः आगच्छति तस्मिन् समये सुखी जनः अपि स्वपत्नीम् अथवा
तस्य पत्नी कण्ठम् आश्लेष इत्युक्ते कण्ठम् आलिङ्गनं कृत्वा स्वीकरोति, अत्यन्तं प्रेमं करोति। अतः तस्य समीपे भवति एव। यथा वयं चलच्चित्रेषु पश्यामः, यदा मेघः आगच्छति तस्मिन् समये किं भवति, यदि प्रेमिका अस्ति तर्हि उभयोः मध्ये किं भवति, आलिङ्गनं कृत्वा एव स्वीकरोति एव। तद्वदेव अत्र किं वदति, कण्ठाश्लेषप्रणयिनी कण्ठम् आलिङ्ग्य कृत्वा स्वीकरोति। कः करोति, न जनः। यस्य समीपे सुखमस्ति तस्य मनः अपि अन्यं किमपि कर्तुमपि अग्रे गच्छति। क्षणमेकं, हा, तस्य मनः अपि किं भवति, अन्यं कार्यं कर्तुं गच्छति। कण्ठाश्लेषप्रणयिनी जने, यस्य समीपे पत्नी अस्ति, परिवारः अस्ति, सः अपि सुखी जनः अपि किं करोति, वर्षाकाले मेघस्य आगमनसमये कण्ठाश्लेषः भवति, कण्ठम् आलिङ्गनं कृत्वा स्वीकरोति। अन्ते वदति, किं पुनः दूरसंस्थे, इदानीं किं वा करोमि, पुनः किं करोमि, यः जनः दूरसंस्थे। हे मेघः, यः जनः दूरे अस्ति सः वा किं करिष्यति। यदा मेघः आगच्छति तस्मिन् समये ये परिवारस्य निकटे भवन्ति ते तु मेघस्य आनन्दं स्वीकुर्वन्ति। भवन्ति यदि गृहे सन्ति, मेघः आगच्छति चेत् पकुडियादिकं कृत्वा खादन्ति, किन्तु यः गृहात् दूरे अस्ति सः वा किं करिष्यति। अतः यक्ष प्रश्नं करोति, वदति, किं वदति, हे मेघः, यदा मेघः आगच्छति तदा सुखी जनः अपि, यदा मेघस्य आगमनं भवति तस्मिन् समये सुखी जनः अपि अन्यथा कार्याय अपि लिप्तः भवति, पुनश्च कण्ठाश्लेषः अपि भवति, स्वस्य प्रणयिनीनां कण्ठम् आश्लेषं कृत्वा स्वीकरोति। किन्तु यः दूरे अस्ति सः वा किं करिष्यति। यस्य निवासः दूरे अस्ति, यः गृहात् दूरे अस्ति, तस्य कृते मेघस्य आगमनम् अथवा गमनस्य कः लाभः नास्ति। सामान्यरूपेण एकवारं पश्यामः, अवगतवन्तः इति चिन्तयामि। सम्पूर्णं यदि श्लोकं वयं पश्यामः, अत्र यक्षः यदा रामगिरिपर्वतस्य उपरि भागे यदा मेघं पश्यति तस्मिन् समये सः मनसि बहु किमपि चिन्तयति। कथञ्चित् अपि सः मेघस्य पुरतः स्थित्वा मनसि दुःखम् आसीत्, तथापि सः कथञ्चित् अपि मेघस्य पुरतः सः तिष्ठति। पुनश्च सः चिन्तयति, यदा मेघस्य आगमनं भवति तदा सुखीजनानां मनः अपि अन्यकार्येषु अपि गच्छति। सुखीजनाः कण्ठ आश्लेषं कृत्वा स्वीकुर्वन्ति, किन्तु यः जनः दूरे तिष्ठति सः वा किं करिष्यति। सः आत्मनं पृच्छति एव, अहं तु दूरे अस्मि, अहं वा किं करिष्ये, मम परिवारः दूरे अस्ति। अग्रे गच्छामः, केचन कष्टशब्दाः सन्ति, तस्य अर्थमपि अवगच्छन्तु। अग्रे केचन प्रश्नाः सन्ति, तेषाम् उत्तरमपि वदन्तु। पूरः इत्युक्ते अग्रे, कौतुकाधानहेतु इत्युक्ते काम उत्पादकहेतु, काम इत्युक्ते किमपि उत्साहवर्धनार्थं। मेघस्य पुरतः सः अस्ति, तथापि तस्य मनसि किमपि उत्साहवर्धनार्थम्। अन्तर्वाष्प, मनसि यत् दुःखं भवति, मनः मध्ये दुःखं भवति, तद् दुःखं वयं प्रकटयितुं न शक्नुमः। कदाचित् गृहे बहु भर्त्सनां कृतवन्तः, नेत्रे अश्रु न आगच्छति, किन्तु मनसि तद् दुःखं भवति, हृदये तद् दुःखं भवति। भूत्यः, अनुचरः इत्युक्ते भूत्यः सेवकः इति वक्तुं शक्नुमः। दध्यौ चिन्तयमास, चिन्तयति। अन्यथा वृत्ति, अन्यविधकार्यं, भिन्नकार्यं, यत् कार्यं वक्तुं न शक्नुमः तद् कार्यं यदा मेघः आगच्छति तदा भवति। चेतः इत्युक्ते मनः। कण्ठाश्लेष इत्युक्ते कण्ठ आलिङ्गनाभिलाषी। दूरसंस्थे इत्युक्ते ये दूरे सन्ति। अग्रे पश्यन्तु, केचन व्याकरणगतचिन्तनानि नाम प्रकृतिप्रत्ययसन्ध्यादिकाः सन्ति। स्थित्वा, स्था प्रत्ययः अस्ति, पुनश्च त्वा, स्था धातुः अस्ति, क्षम्यताम्, अत्र त्वा प्रत्ययः भवति। कथमपि, कथं जुक्त अपि, अत्र आपि इति अवत्। अस्तु, अग्रे अस्ति सुखिनः अपि जुक्त अन्यथा वृत्तिः, पुनः जुक्त दूरसंस्थे। एतत् सर्वं व्याकरणगतबिन्दवः सन्ति, किञ्चित् लिखन्तु एतत्। अग्रे अस्ति केचन प्रश्नाः, पश्यन्तु किमस्ति। कौतुकधानहेतुः कः, कः कौतूहलम् उपार्जयितुं नाम उत्पादयितुम् इच्छति। भवन्तः उत्तराणि अपि कामेण्ट् बाक्स् मध्ये अपि लिखन्तु। कः इच्छति, अत्र कौतुकधानहेतुः, कौतूहलम् उत्पादयितुं कः इच्छति। पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति, यक्षः। राजराजस्य चिरम् अनुचरः कः, अत्र चिरम् इति विलोपं कुर्वन्तु। राजराजस्य अनुचरः कः, यक्षः इति भवति। अन्तर्वाष्पकः आसीत्, यक्षः आसीत्। राजराजस्य इत्युक्ते कः अत्र अर्थमागच्छति। राजराजस्य इत्युक्ते कुबेरः इति अर्थमागच्छति। यक्षाय प्रयुक्ता विशेषणपदानि कानि,
यक्षाय कानि कानि अत्र विशेषणपदानि प्रयुक्तानि पश्यामः चेत् अनुचरः अन्तर्बाष्पः एतद्वयम् एतस्य कृते प्रयुक्तः अस्ति। कौतुकधानहेतुः अपि एकं भवति। पदत्रयम् अत्र अस्ति अन्तर्बाष्प अनुचरः कौतुकधानहेतुः। कः दध्युः दध्युः इत्युक्ते चिन्तयति। कः समयपर्यन्तं चिन्तयति न यक्षः। अनुचरः इति अपि वक्तुं शक्नुमः। राजराजस्य अनुचरः अपि सम्यक् उत्तरं भवति। सामान्यरूपेण यक्षः अपि लेखितुं शक्नुवन्ति। कुत्र स्थित्वा दध्युः दध्युः इत्युक्ते चिन्तयति। कुत्र स्थित्वा चिन्तयति? मेघस्य पुरः स्थित्वा चिन्तयति। कदा जनाः सुखिनः भवन्ति? अत्र उत्तरं भवति मेघालोके। जनाः कदा सुखी भवन्ति इत्युक्ते मेघस्य आगमनसमये जनाः सुखी भवन्ति। सुखिनः जनाः किं कुर्वन्ति? अन्यथा वृत्तिचेतः। उत्तरं भवति अन्यथा वृत्तिचेतः। मेघालोके दूरस्थजनः किं कर्तुं न अर्हति? न कण्ठाश्लेषम्। अत्र उत्तरं भवति कण्ठाश्लेषं कर्तुं न शक्नोति। मित्राणि, एतदेव अद्यतनसत्रमासीत् यत्र वयं मेघदूतस्य तृतीयश्लोकं चर्चां कृतवन्तः। सत्रं कथम् आसीत् कामेण्ट् बाक्स् मध्ये निश्चयेन वदन्तु। यदि सम्यक् आसीत् तर्हि अग्रे अपि स्वमित्रैः साकम् अपि सम्प्रसारयन्तु। पुनश्च मिलामः मित्राणि, तावत्पर्यन्तं जयतु भारतं, वन्दे संस्कृतं, वन्दे मातरं। धन्यवादः मित्राणि, नमस्कारः।